बृहस्पते शुक्लशतनं स्तोत्रम् गुरुर्गुणवरो गोपता गोचरो गोपति प्रियः गुणी गुणवतां श्रेष्ठो गुरुणां गुरुर्व्ययः जेता जयन्तो जयदो जीवोऽनन्तो जयावहः आङ्गिरसोऽध्वरासक्तो विविक्तो धुर्कृत्परः वाचस्पतिर्वशी वच्यो वरिष्ठो वाग्विचक्षणः चित्तशुद्धिकरः श्रीमान् चैत्रः चित्रशशिखण्डिजः बृहद्रथो बृहद्भानुर्बृहस्पतिरभीष्टदः सुराचार्यः सुराराध्यः सुरकार्यहितङ्करः गीर्वाणपोषको धन्यो गीष्पतिर्गिरिशो नघः धीवरोधिषणो दिव्यभूषणो देवपूजितः धनुर्धरो दैत्यहन्ता दयासारो दयाकरः दारिद्र्यनाशको धन्यो दक्षिणायन संभवः धनुर्मिनाधिपो देवो धनुर्बाणधरो हरि आङ्गीरसाध्य संजातः आङ्गीरस्कुलोद्भवः सिन्धुदेशाधिपो धीमान् स्वर्णवर्णश्चतुर्भुजः हेमाङ्गदो हेमवपुर्हेमभूषणभूषितः पुष्यनाथः पुष्यरागमणिमण्डलमण्डितः काशपुष्पसमानाभः कलिदोषनिवारकः इन्द्रादिदेवो देवेशो देवताभीष्टदायकः असमानबलः सत्त्वगुणसम्पद्विभासुरः भूसुराभीष्टदो भूरियशः पुण्यविवर्धनः धर्मरूपो धनाध्यक्षो धनदो धर्मपालनः सर्ववेदार्थतत्त्वज्ञः सर्वापद्विनिवारकः सर्वपापप्रशमनः स्वमतानुगतामरः ऋग्वेदपारगो वृक्षराशिमार्गप्रचारकः सदानन्दः सत्यसन्धः सत्यसङ्कल्पमानसः सर्वागमज्ञः सर्वज्ञः सर्ववेदान्तविद्वरः ब्रह्मपुत्रो ब्रह्मणेशो ब्रह्मविद्याविशारदः समानाधिकनिर्मुक्तः सर्वलोकवशंवदः ससुरासुरगन्धर्ववन्दितः सत्यभाषणः नमः सुरेन्द्रवन्द्याय देवाचार्याय ते नमः नमस्तेऽनन्तसामर्थ्य वेदसिद्धान्तपारगः सदानन्द नमस्तेऽस्तु नमः पीडाहराय च नमो वाचस्पते तुभ्यं नमस्ते पीतवाससे नमो द्वितीयरूपाय लम्बकूर्चाय ते नमः नमः प्रहृष्टनेत्राय विप्राणां पतये नमः गुरुर्गुणवरो गोपता गोचरो गोपति प्रियः गुणी गुणवतां श्रेष्ठो गुरुणां गुरुर्व्ययः जेता जयन्तो जयदो जीवोऽनन्तो जयावहः आङ्गिरसोऽध्वरासक्तो विविक्तो धुर्कृत्परः वाचस्पतिर्वशी वच्यो वरिष्ठो वाग्विचक्षणः चित्तशुद्धिकरः श्रीमान् चैत्रः चित्रशशिखण्डिजः बृहद्रथो बृहद्भानुर्बृहस्पतिरभीष्टदः सुराचार्यः सुराराध्यः सुरकार्यहितङ्करः गीर्वाणपोषको धन्यो गीष्पतिर्गिरिशो नघः धीवरोधिषणो दिव्यभूषणो देवपूजितः धनुर्धरो दैत्यहन्ता दयासारो दयाकरः दारिद्र्यनाशको धन्यो दक्षिणायन संभवः धनुर्मिनाधिपो देवो धनुर्बाणधरो हरि आङ्गीरसाध्य संजातः आङ्गीरस्कुलोद्भवः
सिन्धुदेशाधिपो धीमान् स्वर्णवर्णश्चतुर्भुजः हेमाङ्गदो हेमवपुर्हेमभूषणभूषितः पुष्यनाथः पुष्यरागमणिमण्डलमण्डितः काशपुष्पसमानाभः कलिदोषनिवारकः इन्द्रादिदेवो देवेशो देवताभीष्टदायकः असमानबलः सत्त्वगुणसम्पद्विभासुरः भूसुराभीष्टदो भूरियशः पुण्यविवर्धनः धर्मरूपो धनाध्यक्षो धनदो धर्मपालनः सर्ववेदार्थतत्त्वज्ञः सर्वापद्विनिवारकः सर्वपापप्रशमनः स्वमतानुगतामरः ऋग्वेदपारगो वृक्षराशिमार्गप्रचारकः सदानन्दः सत्यसन्धः सत्यसङ्कल्पमानसः सर्वागमज्ञः सर्वज्ञः सर्ववेदान्तविद्वरः ब्रह्मपुत्रो ब्रह्मणेशो ब्रह्मविद्याविशारदः समानाधिकनिर्मुक्तः सर्वलोकवशंवदः ससुरासुरगन्धर्ववन्दितः सत्यभाषणः नमः सुरेन्द्रवन्द्याय देवाचार्याय ते नमः नमस्तेऽनन्तसामर्थ्य वेदसिद्धान्तपारगः सदानन्द नमस्तेऽस्तु नमः पीडाहराय च नमो वाचस्पते तुभ्यं नमस्ते पीतवाससे नमो द्वितीयरूपाय लम्बकूर्चाय ते नमः नमः प्रहृष्टनेत्राय विप्राणां पतये नमः गुरुर्गुणवरो गोपता गोचरो गोपतिप्रियः गुणी गुणवतां श्रेष्ठो गुरुणां गुरुर्व्ययः जेता जयन्तो जयदो जीवोऽनन्तो जयावहः आङ्गिरसोऽध्वरासक्तो विविक्तो ध्वरकृत्परः वाचस्पतिर्वशी वच्यो वरिष्ठो वाग्विचक्षणः चित्तशुद्धिकरः श्रीमान् चैत्रः चित्रशशिखण्डिजः बृहद्रथो बृहद्भानुर्बृहस्पतिरभीष्टदः सुराचार्यः सुराराध्यः सुरकार्यहितङ्करः गीर्वाणपोषको धन्यो गीष्पतिर्गिरिशो नघः धीवरोधिषणो दिव्यभूषणो देवपूजितः धनुर्धरो दैत्यहन्ता दयासारो दयाकरः दारिद्र्यनाशको धन्यो दक्षिणायन संभवः धनुर्मिनाधिपो देवो धनुर्बाणधरो हरि आङ्गीरसाध्य संजातः आङ्गीरस्कुलोद्भवः सिन्धुदेशाधिपो धीमान् स्वर्णवर्णश्चतुर्भुजः हेमाङ्गदो हेमवपुर्हेमभूषणभूषितः पुष्यनाथः पुष्यरागमणिमण्डलमण्डितः काशपुष्पसमानाभः कलिदोषनिवारकः इन्द्रादिदेवो देवेशो देवताभीष्टदायकः असमानबलः सत्त्वगुणसम्पद्विभासुरः भूसुराभीष्टदो भूरियशः पुण्यविवर्धनः धर्मरूपो धनाध्यक्षो धनदो धर्मपालनः सर्ववेदार्थतत्त्वज्ञः सर्वापद्विनिवारकः सर्वपापप्रशमनः स्वमतानुगतामरः ऋग्वेदपारगो वृक्षराशिमार्गप्रचारकः सदानन्दः सत्यसन्धः सत्यसङ्कल्पमानसः सर्वागमज्ञः सर्वज्ञः सर्ववेदान्तविद्वरः ब्रह्मपुत्रो ब्रह्मणेशो ब्रह्मविद्याविशारदः समानाधिकनिर्मुक्तः सर्वलोकवशंवदः ससुरासुरगन्धर्ववन्दितः सत्यभाषणः
नमः सुरेन्द्रवन्द्याय देवाचार्याय ते नमः नमस्तेऽनन्त सामर्थ्य वेद सिद्धान्त पारगः सदानन्द नमस्तेऽस्तु नमः पीडाहराय च नमो वाचस्पते तुभ्यं नमस्ते पीतवाससे नमो द्वितीय रूपाय लम्बकूर्चाय ते नमः नमः प्रहृष्टनेत्राय विप्राणां पतये नमः इति श्री बृहस्पते अष्टोत्तरशतनाम स्तोत्रम्